गणपति षोडश नामावली स्तोत्रम् सुमुखश्च एकदन्तश्च कपिलो गजकर्णिकः लम्बोदरश्च विकटो विघ्नराजो विनायकः धूमकेतुर्गणाध्यक्ष फालचन्द्रो गजाननः वक्रतुण्डः सूर्पकर्णो हेरम्बः स्कन्दपूर्वजः षोडशेतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे संग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। दक्षिणामूर्ति स्तोत्रम् ॐ नमः परमात्मने शुद्धज्ञानमूर्तये निर्मलाय शान्ताय दक्षिणामूर्तये नमः। गुरवे सर्वलोकानां विषये भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। सरस्वती स्तोत्रम् सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। पद्मपत्र विशालाक्षी पद्मकेसरी वर्णिनी नित्यं पद्मनाभं देवी सा मां पातु सरस्वती। या या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्मच्युतशङ्कर प्रभृतिः देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा। स्तोत्रम् अरुणां करुणातरङ्गिताक्षीं दुर्गपाशाङ्कुशा पुष्पबाणचापाम् अनिमादिव्याप्तां मयूखे अहं नित्येव भावये भवानी ध्याये पद्मासनस्तां विकसितवदनां पद्मपत्रायताक्षीं हेमां गीतवस्तां करकलितलसदेवां पद्माम्बराङ्गी सर्वालङ्कारयुक्तां सकलमवयवां भक्तनम्रां भवानी श्रीविद्यां शान्तमूर्तिं सकलसुरनुतां सर्वसम्पत्प्रदात्रीं सकुङ्कुमविलेपनाम् अलिकचुण्डिकसूरिकां समान्धहस्ते क्षणां ससरचापकासंसुषाम् अशेषजालमोहिनी अरुणमाल्याभूषाम्बरां हनुमान स्तोत्रम् मनोजवं मारुतितुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। यत्र यत्र रघुनाथं कीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि भगवद्गीता अद्वेष्टा सर्वभूतानां मैत्रकरुण एव च निर्ममो निरहंकारः समदुःखसुखक्षमे सन्ततः सततं निश्चयः मयर्पिता मनोबुद्धिः यो मद्भक्तः स मे प्रियः। यस्मान्नोदुजते लोको लोकान्नोदुजते च यः हर्षमर्षभयोद्वेगैर्मुक्तो यः स च मे प्रियः। अन्यपेक्षया सचेतविषो उदासीनो ज्ञातव्यः सर्वारम्भपरित्यागी यो मद्भक्तः स मे प्रियः। महालक्ष्मी अष्टकम् नमस्ते महामाये श्रीपीते सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोस्तुते। नमस्ते गरुडारूढे कोलासुरभयङ्करे सर्वपापहरे देवी महालक्ष्मी
बुद्धिविवर्धनकारणलिङ्गं सिद्धसुरासुरवन्दितलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं कनकमहामणिभूषितलिङ्गं फणिपतिवेष्टितशोभितलिङ्गं दक्षसुयज्ञविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं कुङ्कुमचन्दनलेपितलिङ्गं पङ्कजहारसुशोभितलिङ्गं पञ्चप्रभावविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं देवगणार्चितसेवितलिङ्गं भावय भक्तिविदेव च लिङ्गं दिनकरकोटिप्रभाकरलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् अष्टदलोत्परिवेष्टितलिङ्गं सर्वसमुद्भवकारणलिङ्गम् अष्टदरिद्रविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं सुरगुरुसुरवरपूजितलिङ्गं सुरवनपुष्पसदाचितलिङ्गं परात्परं परमात्मकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं लिङ्गाष्टकमिदं पुण्यं यः पठेत् शिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते। जय गुरुदेव। जय गुरुदेव। Very good.